नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीयवैज्ञानिकाः इत्यस्य विषयस्य चतुर्थभागस्य विषये आलोचनां कुर्मः। चतुर्थभागस्य विषयस्य नाम भवति वैज्ञानिकचरकाः। तर्हि आयान्तु विषयारम्भं कुर्मः। आयुर्वेद चिकित्साशास्त्रस्य आचार्यरूपे चरकाः प्रसिद्धिम् अलभत। चरकस्य जन्मसमयः जन्मस्थानमित्यादिषु विषयेषु अस्माभिः किमपि द्राढ्यं प्रमाणं न प्राप्तम्। इतिहासोऽपि चरकस्य विषये मौनम् एव अवलम्बते। चरकेण रचिता चरकसंहिता भवति। अद्यापि आयुर्वेदछात्राः चरकसंहिताम् अधीयते। फ्रांस् देशस्य प्रसिद्धविद्वान् सिल्वान् लेवी महोदयस्य कथनं यद् बौद्धधर्मग्रन्थं त्रिपीटकम् अहम् अपश्यम्। तस्मिन् त्रिपीटके ग्रन्थे चरकस्य नाम लिखितम् अस्ति। स भारतस्य कुषाणसाम्राज्यः कनिष्कस्य राजवैद्यः आसीत्। 200 तमे कनिष्कः भारतस्य सम्राट्। इतिहासविदां मतानुयायी ज्ञायते यत् प्रथमशताब्द्याम् उत्तरभारते कनिष्कः शास्ति स्म। तदा चरकनामकः कश्चन वैद्यः तद्राजसभायां राजवैद्यः आसीत्। अतः यः चरकसंहिताम् अलिखत् चरकः स एव चरकः कनिष्कस्य राजसभायां राजवैद्यः आसीदिति। अतः चरकसंहितायाः रचयिता स एव चरकः भवति इति केचित् सन्दिहन्ति। चरकः बौद्धः आसीत्। अतः चरकेण अनुप्रणीतः सन् कनिष्कोऽपि बौद्धधर्मं स्वीकृतवान् इति केचित् वदन्ति। महर्षि पाणिनि स्वकीये ग्रन्थे चरकस्योल्लेखम् अप्यकरोत्। अस्मादनुमीयते पाणिनेः पूर्ववत्ययं चरकः इति। महर्षि पतञ्जलिः आदावेव चरकसंहिताम् आश्रित्य भाष्यम् अलिखत्। भाष्यमद्याप्युपलभ्यते। पतञ्जलिनः कालः 175 ईशापूर्वः इति मनुते। अस्माच्चरकोऽपि तत्पूर्ववर्ती इति ज्ञायते। केचित्तु पाणिनेः कालः ईशापूर्वः 500 इति मन्वते। अस्माच्चरकाः एताभ्यां पाणिनिपतञ्जलिभ्यां पूर्ववर्ती इति स्वीक्रियते। आयुर्वेदस्य सर्वप्राचीनः ग्रन्थः भवति चरकसंहिता। सोऽपि ग्रन्थः संस्कृतभाषायां गद्यपद्ययोः लिखितः अस्ति। चरकेण विरचितेषु
ग्रंथेषु आयुर्वेद संहिता अन्यतमा भवति। एतेषु षड्सु ग्रंथेषु अग्निवेशस्य ग्रंथः अधिकाः प्रसिद्धः आसीत्। अग्निवेशस्य ग्रंथं चरकाः कालांतरे अधीत्य नवीन रूपेण च रूपायितं कृत्वा किंचित् योजयित्वा चरक संहिता नाम्न्या कारितवान्। काश्मीरस्य वैद्याः दुग्धबलाः चरक संहितायाः अपूर्णभागं पूरयित्वा सम्पादयामास। चरक संहितामाश्रित्य एकादश शताब्दीतः आरभ्य षोडश शताब्दीं यावत् चक्रपाणिः, श्रीकण्ठः, वाचस्पतिः, कंठदत्तः इत्यादयः विद्वांसः नैकाः टीकाः व्यलिखन्। तथा आयुर्वेद विज्ञानस्य महान् वेत्ता चरकः भवतीति अंगीचक्रु। कालांतरे तज्ज्ञानेन प्रभावितः सन्तः विद्वांसः तमेव अवतारी इति प्राचीकसन्। स सर्वेषां वेदानां वेत्ता आसीत्। ऋषिपुत्रत्वेन धरायामस्यां शेषनाग अवतार रूपेण अवततार। चरक शब्दस्यार्थः भवति चलनम्। अर्थात् अयं चरकः दूरं दूरं गत्वा लोकान् आयुर्वेदस्य ज्ञानम् अददात्। अस्मादस्य नाम चरकः इत्यापतितः आसीत्। चरक संहितायाम् 8 खण्डाः सन्ति। ग्रन्थोऽयं 120 अध्यायेषु विभक्तः विद्यते। चरक संहितायाः प्रथमखण्डे सूत्रस्थाने औषधि विज्ञानम्, आहारं, पथ्यं, शारीरिक मानसिक रोगाणाम् उल्लेखः वर्तते। द्वितीय खण्डे निदानस्थाने प्रमुख रोगाणां कारणं स्पष्टयामास। तृतीय खण्डे विमानस्थाने शरीरवर्धक भोजनानां विषये अवगमयामास। चतुर्थ खण्डे शरीरस्थाने शारीर रचना चिकित्सा विषये स वर्णितवान्। षष्ठ खण्डे चिकित्सा स्थाने केषांचन विशेष रोगाणां चिकित्सायाः उल्लेखम् अकरोत्। सप्तम खण्डे कल्पस्थाने तथा अष्टम खण्डे च सिद्धिस्थाने च विशेषोपचाराणाम् उल्लेखः तेन विहितः अस्ति। आयुर्वेद दृष्ट्या चरक संहिता एकः महत्वपूर्णः ग्रन्थः भवति। तथा च तत्कालीनः सामाजिक गतिविधीनां विषये ज्ञातुं ग्रन्थेऽस्मिन् चरकः आयुर्वेदम् अतिरिच्य अन्यान् नैकान् विषयान् संयोजयामास। चरकस्य मते आयुर्वेदस्य शिक्षां केवलं ब्राह्मण क्षत्रिय वैश्य शूद्राः एव प्राप्नुवन्ति। आयुर्वेदस्य ज्ञानं धनम् अर्जनाय नास्ति, अपितु लोकेभ्यः उपकाराय विद्यते। क्षत्रियस्य कर्तव्यं यद् आयुर्वेदस्य ज्ञानम् आसाद्य स्वास्थ्यं सम्यक् करोतु, येन शत्रुभ्यः देशरक्षां कर्तुं
प्रभवेत्। आयुर्वेद ज्ञानं प्राप्य वैश्याः धनम् अर्जयति चेन्न दोषाय। चरकस्य ग्रन्थोऽयं चरकसंहिता अरबी भाषायाम् अनूदिताः अभूत्। इदानीन्तनकाले चिकित्सा विज्ञाने विद्यावारिध्युपाधि लब्धवतां छात्राणां कृते हिपोक्रेटिस् सदृशाः शपथाः नेयाः। हिपोक्रेटिस् प्राचीन यूनान देशस्य प्रसिद्ध चिकित्सकः आसीत्। प्राचीन काले भारते वैद्यक व्यवसाय कृतवतां छात्राणां कृते चरक संहितायां काश्चन प्रतिज्ञाः लिखिताः सन्ति। तासां प्रतिज्ञानां पालनम् अवश्यमेव विधातव्यम्। विद्यार्थी प्रत्यहः स्नानध्यानं च कृत्वा स्वशरीरं पावयेत्। यागेन देवाः तुष्याः। तदनु गुरोः आशीर्वादं स्वीकृत्य प्रतिज्ञां कुर्युः। आजीवनं ब्रह्मचारी व्रतं पालनीयम्। ऋषीणां सदृशः वेषाः धारणीयाः। कस्मैचिदपि द्वेषः नैव कर्तव्यः। साधारण भोजनं कुर्यात्। हिंसां नैव आचरेत्। रोगिणाम् उपेक्षा नैव कर्तव्या। रोगिणां सेवा करणीया। रोगिणां सेवा परमधर्मः इति चिन्त्यम्। यः कोऽपि परिवारो वा भवतु तत्र एत्य सेवां कुर्यात्। गुरुं सदा गुरु इति चिन्तनीयाः। कस्यामपि परिस्थितौ वैद्यः रोगिभिः साकं शत्रुतां नैव आचरेत्। रोगी गृहस्य वार्तां नान्यत्र प्रकटयेत्। आयुर्वेदस्य ज्ञाता भवितुम् उपायाः न सरलाः भवति। सर्वदेव ज्ञानस्य संग्रहणे तत्परो भवितव्यः। चरक संहितायाम् एतासां प्रतिज्ञानां विषये विस्तृता अपि वर्णना अस्ति। अत्र केवलं संक्षेपेण उक्ता अस्ति। ग्रन्थेऽस्मिन् चरकाः छात्राणां कर्तव्यानां विषये विस्तारशः चर्चितवान्। चरकाः चरकसंहितायां बालकस्योत्पत्तिः विकासादीनां विषये अवर्णयत्। तथा शरीराणां विचित्राङ्गानां निर्माण गठन कार्यादीनां विषये पुंखानुपुंखरूपेण वर्णयामास। विभिन्न प्रकारकाः रोगाः सन्ति। तेषां समेषां रोगाणां लक्षणम् उपचारम् आयुर्वेद औषधीनां नाम गुणौषधीनां विषये च चर्चितवान्। एवमेव चरकाः चिकित्साशास्त्रस्य नैकाः शाखाः शस्त्रचिकित्सा प्रसवचिकित्सादिषु परिचिताः आसीत्। आयुर्वेद चिकित्सा जगति सर्वदेव तस्य चरकस्य
आयुर्वेद वैज्ञानिकस्य चरकस्य नाम अमरत्वमेति इति नात्र संशयः। अद्य एतावत् पर्यन्तम् भारतीय वैज्ञानिकाः इत्यस्य विषयस्य चतुर्थभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः पञ्चमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।